नमः। श्री सरस्वत्यै नमः। श्री कृष्णचंद्राय नमः। श्रीमद् भगवद गीता का पाठ नित्य करना चाहिए। यदि आप नित्य पाठ ना करें तो नित्य श्रीमद् भगवद गीता के किसी एक अध्याय का पाठ आप नित्य श्रवण करें। इस नित्य श्रवण पाठ से भी आपको पाठ करने का फल प्राप्त होगा। श्रद्धापूर्वक यदि आप पाठ श्रवण करते हैं तो आपको श्रीमद् भगवद गीता के पाठ श्रवण का फल मिलेगा और आप भगवान की ओर अग्रसर होंगे। आपके घर की आसुरी शक्तियों का नाश होगा। किसी भी प्रकार आपके घर में अमांगलिक शक्तियां प्रवेश नहीं कर पाएंगी। आपका जीवन सुखमय होगा, सुखी रहेगा। अपने घर में नित्य इस पाठ को चलाएं, लगाएं और इस पाठ की ऊर्जा का प्रवाह अपने घर में करें। तो आइए गीता के 2 अध्याय का पाठ श्रवण करते हैं। 2 अध्यायः संजयवाच तं तथा कृपयावेष्टमस्त्रपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्योवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाङ्कसमलमिदं विषमे समुपस्थिते अनार्यजुष्टं स्वर्गं कीर्तिकरमर्जुन क्लेब्यं मास्मगमः पार्थ नैतत्तोपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परं तपो। अर्जुन वाच कथं भीष्महं संख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हावरिसूदन। गुरून् हत्वा हि महानुभावा श्रेयभोक्तुं वैक्षमपयेह लोके हत्वार्थकामास्तु गुरोनिहैव भुञ्जीय भोगान् रुधिराक् प्रदग्धान्। न चैतवद्महाकतरन्नो गरियो यद्वा जयेम यदि वा नो जयेयुः यानेव हत्वा न जिजीविषामस्ते स्थितां प्रमुखैर्धार्तराष्ट्राः। कार्पण्यदोषोपहतः स्वभावः प्रक्षामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयः सा निश्चितं ब्रूहि तन्मे शिष्यस्य तेऽहं साधिमा त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनोद्यात् यक्षोकमक्षोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्। संजय वाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परं तपो यो नायोत्सैति गोविन्द मुक्ततोष्णी बभूवः।
तमुवाच ऋषिकेशः प्रहसन्निव भारत सैन्योरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यानन्वशोचस्त्वं प्रज्ञावादांश भाषते गतासो निगतासोश्च नानुशोचन्ति पण्डिताः। नात्वेवाहं जातो नासं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन्यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र नामुह्यति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा आगमापायनो नित्यास्तास्ततेजस्य भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरां सौमृतत्वाय कल्प्यते। नासतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शवे। अविनाशी तो तद्विद्धेन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हसि। अन्तवन्तय मे देहा नित्यशोक्ता शरीरिणाः अनाशिनो अप्रमेयस्य तस्मात् युध्यस्व भारत। यायेनं वेति हन्तारं यश्चैनं मन्यते हतम् उभोतो नाभिजानीतो नायं हन्यते नायं हन्ति न हन्यते। न जायते मृते वा कदाचित् नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं यायेनामजमव्ययं कथं सा पुरुषः पार्थ कङ्घाति यति हन्तिकम्। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकाः न चैनं क्लेदयन्त्यापो न शोषयति मारुताः। अच्छेद्योऽयमदाह्यो यमत्क्लेद्यो शोषयेव च नित्याः सर्वगता स्थाणुरचलोऽयं सनातनः। अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वेनं नानुशोचतो मर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैव शोचितो मर्हसि। जातस्य हि ध्रुवो मृत्यो ध्रुवं जन्म मृतस्य च तस्मात् परिहारार्थे
न त्वं शोचतो मर्हसि। अव्यक्तादीनि भूतानि व्यक्तमद्धानि भारत, अव्यक्तानिधनान्येव तत्र का परिवेदना। आश्चर्यवत् पश्यति कश्चिदेन माश्चर्यवत् वदति तथैव चान्यः, आश्चर्यवद् वदति तथैव चान्यः, आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यमबद्धोऽयं देहे सर्वस्य भारत, तस्मात् सर्वाणि भूतानि न त्वं शोचतो मर्हसि। स्वधर्ममपि चावेक्ष नाविकाम्पेतुमर्हसि, धर्मादियुद्धाश्रयोऽन्यत् क्षत्रियस्य न विद्यते। यद्रक्षया चोपपन्नं स्वर्गद्वारमपावृतं, सुखिनः क्षत्रियाः पार्थो लभन्ते युद्धमीदृशम्। अथ चेत्त्वममम धर्मं संग्रामं न करिष्यसि, ततः स्वधर्मकीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्ति चापि भूतानि कथयिष्यन्ति ते व्ययां, संभावितस्य च कीर्ति मरणादतिरिच्यते। भयादरणादुपरतं मत्सन्ते त्वां महारथाः, येषां च त्वां बहुमतो भूत्वा यास्यसि लाघवम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा मोक्षसे महीम्, तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयाः। सुख दुःखे समे कृत्वा लाभलाभो जयाजयौ, ततो युद्धाय युज्यस्व नैवं पापं वाप्स्यसि। एषा ते विदा सांख्ये बुद्धिर्योगे त्वमां शृणु, बुद्धियुक्तो यथा पार्थ कर्मबन्धं प्रहास्यसि। नेहाविक्रमनाशोस्ते प्रत्यवायो न विद्यते, स्वल्पमभ्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धे रेके है कुरु नंदन, बहुशाखाः अनन्तास्य बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचं प्रवदन्ता विपश्चिताः, वेदवादरताः पार्थ नानदस्तेति वादिनाः। कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां, क्रिया विशेष बहुलां भोगेश्वर्य गतिं प्रति। भोगेश्वर्य प्रसक्तानां तयापहृत चेतसां, व्यवसायात्मिका बुद्धे समाधौ न विधीयते। त्रैगुण्य विषया वेदा निस्त्रैगुण्ये भवार्जुनो, निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमयात्मवान्। यावानर्थोदपाने सर्वतः सम्प्लतोदके, तावान् सर्वेषु भो वेदेषु ब्राह्मणस्य विजानताः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन, मा कर्मफल हेतुर्भूर्मा ते संगोऽस्त्वकर्मणि। योगस्था कुरु कर्माणि संगं त्यक्त्वा धनञ्जय,
सिद्ध सिद्धो समो भूत्वा समत्तं योगयोच्यते दूरेण हयवरं कर्म बुद्धियोगान् धनञ्जय बुद्धौ शरणमन्वेक्ष कृपणा फलहेतवः बुद्धियुक्तो जहातिह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्य योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्म बन्धव निर्मुक्ताः पदं गच्छन्त नामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यते तदा गन्तासि निर्वेदं श्रोतव्यस्य सुतस्य च श्रुते विप्रतिपन्ना ते यदा स्थास्यसि निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि अर्जुन वाचो स्थित प्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थित प्रज्ञा किं प्रभासेन सीमासीत व्रजेत किम् श्री भगवान् वाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनः तुष्टा स्थितप्रज्ञस्तुच्यते दुःखेषु न उद्विग्नमनः सुखेषु विगतस्पृहा वीतरागभयक्रोधा स्थितधीर्मुनिरुच्यते यः सर्वत्रानाभसनेहस्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संघर्ते चायं कौर्मोऽङ्गानि सर्वशाः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिना रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यतते अपि कौन्तेय पुरुषस्य विपश्चिताः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य यास्ते मनसा तानि सर्वाणि संयम्य युक्तया सेत मत्पराः वसेः यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसा संगस्तेषुपजायते संगात् संजायते कामात् कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तैस्तु विषयानिन्द्रियश्चरन् आत्मवश्ये विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरसोपजायते प्रसन्नचेतसो हासु बुद्धयो बुद्धे परविशिष्यते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तस्य कुतः सुखम् इन्द्रियाणां च चरतां यन्मनोनुधीयते तदस्य हरति प्रज्ञां वायुर्नावमिवाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः अपूर्णमानमचलप्रतिष्ठां समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे सा शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहा
निर्ममो निरहंकाराः सा शान्तिमधिगच्छति। एषा ब्राह्मे स्थितिः पार्थो नयनां प्राप्य मुह्यति। स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमक्षति। ॐ तत्सदिति श्रीमद्भगवद्गीता सोपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगो नाम द्वितीयाः। बोलिए कृष्णचंद्र भगवान की जय। राधा रानी सरकार की जय। बोलिए वृंदावन बिहारी लाल की।